अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। नमस्कारः। अहं डॉक्टर माधवेश्वर चौधरी कनिष्ठोपाध्याय कक्षायाः व्याकरणशिक्षणे स्वागतं व्याहरामि। प्रकृतिभाव संधेः स्वरवर्णानां स्वरवर्णैः सह अर्थात अच प्रत्याहारस्थ वर्णैः सह समीपतया मेलनेन यदा परिवर्तनं न जायते तदा प्रकृतिभाव संधेः भवति। अथवा स्वर संधौ संधेः अभावः प्रकृतिभाव संधेः भवति, अथवा स्वर संधौ स्वभावेन अवस्थानं प्रकृतिभाव संधेः कथ्यते। सिद्धांत कौमुद्यां पृथक रूपेण प्रकरणे प्रकृतिभाव संधेः अस्ति, परंतु स्वर संधेः भेदः एव प्रकृतिभाव संधेः अस्ति इति। प्रकृतिभाव संधेः प्रकृतिभाव संधि विधायकं सूत्रम अस्ति प्लुत प्रगृह्या अचि नित्यम्। एतेचि परे नित्यं प्रकृत्या स्युः, अर्थात प्लुत संज्ञक परे यदि अच प्रत्याहारस्थ वर्णाः सन्ति तदा प्रकृतिभाव संधेः भवति, अर्थात तत्र संधेः अभावः भवति। तत्र किमपि परिवर्तनं न भवति। तथा प्रज्ञस्य संज्ञक परे यदा अच प्रत्याहारस्थ वर्णाः सन्ति तदा प्रकृतिभाव संधेः भवति। अत्रापि संधेः अभावः भवति। किमपि परिवर्तनं न भवति। प्रकृतिभाव संधि अत्र नित्यम अस्ति, अर्थात अनिवार्य रूपेण प्रकृतिभाव संधि भवति। प्लुत संज्ञा प्लुत संज्ञा विधायकं सूत्रम अस्ति दूरात् धूते च। दूरात् संबोधने यद वाक्यं तस्य तेह प्लुतः स्यात् इति सूत्रस्य वृत्तिः अस्ति। दूरात् संबोधने अर्थात कश्चित् जनः देवदत्तम् आह्वयति, परंतु देवदत्तः न शृणोति, तदा पुनः सः जनः उच्चैः वदति
येन दूरे यः देवदत्तः अस्ति सः श्रोतुं संलग्नः भवेत्। अतः दूरात् संबोधयति कश्चित् जनः देवदत्तम्। एतस्मिन् समये अर्थात् यदा दूरात् संबोधनं भवति तस्मिन् समये वाक्यस्य टेः प्लुत संज्ञा भवति। अर्थात वाक्यस्य टी संज्ञकस्य प्लुत संज्ञा भवति। सक्तूं पिब देवदत्त अस्मिन् वाक्ये कश्चित् देवदत्तम आह्वयति। अतः तकारे यः अकारः सः टी संज्ञकः अस्ति। अतः तस्य टेः प्लुत संज्ञा भवति। यस्य प्लुत संज्ञा भवति तस्य प्लुत प्रगृह्या अच नित्यम इति सूत्रेण प्रकृतिभाव भवति। अर्थात प्रकृतिभाव संधेः भवति। अत्र प्रकृतिभाव संधि पश्चात किमपि परिवर्तनं न भविष्यति। द्वितीयम् उदाहरणं पश्यामः वयम्। एहि कृष्ण अत्र गौः चरति। कश्चित् ग्वालः कृष्णम् आह्वयति। आह्वान समये संबोधनं दूरात् भवति। दूरात् संबोधने वाक्ये अर्थात संबोधन वाक्ये कृष्ण इत्यत्र नकारे यः अकारः तस्य प्लुत संज्ञा भवति। प्लुत संज्ञा कारणात् प्लुत प्रगृह्या अच नित्यम इति सूत्रेण प्रकृतिभाव भवति। अर्थात किमपि परिवर्तनं न भवति। प्रकृतिभाव संधि पश्चात णकारे परे अकारः अस्ति। अत्र दीर्घ संधेः प्राप्तिः भवति। परंतु प्रकृतिभाव संधि पश्चात अन्यः संधि न भवति इति। प्रगृह्य संज्ञा ईदु दे द्विवचनम प्रगृह्यम। ईदु दे दंतम द्विवचनम प्रगृह्यम स्यात् इति सूत्रस्य वृत्तिः अस्ति। ईत ऊत एत द्विवचनम प्रगृह्यम। ईत इत्यत्र तकारः अस्ति। सः तकारः तपर्करणस्य अस्ति। तपर्करण कारणात् तत्कालस्य अर्थात दीर्घ इकारस्य बोधम कारयति
सः तकारः। ऊत अर्थात दीर्घ उकारः। एत एकारः। एवं प्रकारेण त्रिषु स्थानेषु तपर्करण कारणात् दीर्घ इकारस्य दीर्घ उकारस्य एकारस्य च बोधः भवति। परन्तु एते द्विवचनान्तं स्युः। द्विवचने दीर्घ इकारस्य दीर्घ उकारस्य एकारस्य च प्रगृह्य संज्ञा भवति। उदाहरणेन पश्यामः वयं हरि एतौ इत्यत्र रकारे दीर्घ इकारः अस्ति। एषः दीर्घ इकारः द्विवचनस्य अस्ति, अर्थात हरि शब्दस्य प्रथमा द्विवचने हरि भवति। अतः द्विवचनान्त दीर्घ इकारः अस्ति। अतः ईदुदे द्विवचनं प्रगृह्यम् इति सूत्रेण प्रगृह्य संज्ञा भवति। प्रगृह्य संज्ञा पश्चात प्लोत प्रगृह्या अच नित्यम इति सूत्रेण प्रकृतिभाव संधेः भवति। द्वितीयम् उदाहरणं पश्यामः। विष्णु इमौ अत्र दीर्घ उकारः अस्ति। द्विवचनान्त रूपम् अस्ति। अत्र विष्णु विष्णु अर्थात प्रथमा द्विवचने विष्णु शब्दस्य रूपम् अस्ति। दीर्घ उकारान्त उकारस्य द्विवचन कारणात् ईदुदे द्विवचनं प्रगृह्यम् इति सूत्रेण प्रगृह्य संज्ञा भवति। तथा प्लुत प्रगृह्या अच नित्यम इति सूत्रेण प्रकृतिभाव संधेः भवति। गंगे अमु इत्यत्र गंगे स्थित यः एकारः सः एकारः द्विवचनान्त अस्ति। गंगा शब्दस्य प्रथमा द्विवचने रूपं भवति गंगे। अतः द्विवचनान्त एकारस्य प्रगृह्य संज्ञा भवति, अर्थात गंगे शब्दस्य प्रगृह्य संज्ञा भवति। तथा प्लुत प्रगृह्या अच नित्यम इति सूत्रेण प्रकृतिभाव संधेः भवति। प्रकृतिभाव संधि कारणात् त्रिषु स्थानेषु पुनः संधेः न भवति। सर्वत्र यत्र कुत्रापि प्रकृतिभाव संधि भवति तत्र प्रकृतिभाव संधि पश्चात पुनः संधेः न भवति इति। रीत्यकः प्रकृतिभाव संधि विधायकं सूत्रम् अस्ति। रीति परे अकः प्राग्वद्वा इति सूत्रस्य वृत्तिः अस्ति। प्राग्वद अर्थात प्रकृतिभाव संधि भवति। वा
अर्थात विकल्पेन। पदान्ताः इत्येव अर्थात पदान्ते अकः परे यदि ऋकारः अस्ति तदा प्रकृतिभाव संधेः भवति विकल्पेन। पदान्तः अक् परे ऋकारः अस्ति चेत् प्रकृतिभाव संधेः भवति विकल्पेन। एकदा संधेः भविष्यति एकदा संधेः न भविष्यति। उदाहरणेन पश्यामः वयं ब्रह्म ऋषिः अत्र मकारे अकारः अस्ति अक् प्रत्याहारस्थ अकारः। ऋषिः इत्यत्र ऋकारः अस्ति। ऋकारे परे अकारस्य प्रकृतिभाव संधेः भवति ऋत्यकः इति सूत्रेण। तदा ब्रह्म ऋषिः इति रूपं सिद्धम्। प्रकृतिभाव संधि पश्चात अकार ऋकारयोः मध्ये अन्यः संधेः न भविष्यति। अतः ब्रह्म ऋषिः इति रूपं संधियुक्तम् अस्ति इति। यदा सूत्रं विकल्पः अस्ति तदा मकारे अकारः अस्ति ऋषिः इत्यत्र ऋकारः अस्ति आद्गुणः इति सूत्रेण अकार ऋकारयोः स्थाने अकारः भवति गुणः। सः अकारः ऋकार कारणात् उरण रपरः इति सूत्रेण रेफेन सह अर्थात रकारेण सह प्रवर्तते। अर्थात उरण रपरः इति सूत्रेण रपर कारणात् अर भवति। ब्रह्म और शिः संयोगे ब्रह्मर्षिः इति सिद्धम्। इति।